विष्णु सूक्तम्। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्वी नावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ विष्णुनुतं बीजानि पवचं चं पार्थिवानि दीवामेरो गङ्गंसि जो अस्वस्थाय दुत्तरदं सदत्तम् बीचक्रमणस्थोरुकाय विष्णुरारणटमोऽसि विष्णुः तिष्ठमोऽसि विष्णुः प्रसन्नपस्तेत विष्णुः शूरसिंह विष्णुध्रुवमोऽसि वैष्णवमोऽसि विष्णुवेत्ता तदस्सं प्रियमोऽभिप्रार्थयस्याम नरजत्र देवयावमदन्ति गुरुक्रमस्य सहि बन्धुरी तथा विष्णुः पदे परमे मर्तवायुत्सम् प्रतोदिष्णुं स्तवति विज्ञाय निगणाभिमहकुचरगिरिष्ठा जस्सरुषत्रिषु विक्रमाणेषु ओदीख्यन्ति भुवनानि विश्वा परमात्मया तनुवा विधानो न ते मोहितमम्ब सुवन्ति। उवेते विद्मरयोषि पितृपा विष्णुदेवताम् परमस्य विश्वे विचक्रमे पृथिवीमेषयेताम् क्षेत्रय विष्णुमनुषे दशस्वान सुभाषयश्च कीरयजनाश रुकितिकं सुजनिमाचकार श्रीवेदं पृथिवीमेषयेताम् विचक्रमे शतोच्च संहिता रविशूरस्तं पवसन्त बीजान् यथाग्नपहस्रस्थविरस्य नाम अत देवाय वस्तनजत विष्णुविचक्रमे इति वास्तप्तो धामभिः इदमे विष्णुविचक्रमे मेधानिराधे पदम् समूढमस्य पादं सुरेतानिपदाम् विचक्रमे विष्णुगप्पाय दापः तत् धर्माणि धारयन् विष्णुं कर्माणि पश्यत जत व्रतानि प्रपस्ते इन्द्रशशुजुषस्पशखां तद विष्णुः परमां पदगम् सदा पश्यन्ति शूरायः दिवि चक्षुरात् तवं तद्विप्राश विप्रनाम जाग्रीवासं सम्पमिन्धते विष्णुं जोद् परमं पदम् पर्याप्तयनन्तरायाय सर्वस्तमोति रात्रयुत्तममभवति सर्वसाप्तैः सर्वसंजितैः सर्वमिव यनाप्नोति सर्वं जयति। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्वी नावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः।